निगमाय सुकर्म बोधिने मुनये जैमिनये च सूत्रिणे शबराय च भाष्यकारिणे नम ईशाय कुमारिलात्मने। वयमिदानीं स्वयम् इति पाठ्यक्रमे स्मः। प्रकृतपाठ्यक्रमस्य नाम भवति मीमांसादर्शनस्य परिचयः इति। अहं डॉक्टर श्रीराम एएस काशी हिंदू विश्वविद्यालयस्य संस्कृत विद्या धर्मविज्ञान संकायस्य धर्मशास्त्र मीमांसा विभागे सहायक आचार्यः अस्मि। सर्वेभ्यः स्वागतम्। मीमांसा इति विचारः अस्मिन् चलति। अध्यापन संख्या भवति द्वितीया। अध्याप्यमान विषयः भवति मीमांसा। मीमांसायाः नामान्तराणि, मीमांसायाः आवश्यकता इति। मीमांसायाः स्वरूपं किम् इति मीमांसायाः परिचयं वयं प्राप्नुमः। मीमांसायाः नामानि कानि सन्ति, किं किं नाम वर्तते, कीदृशगुणाः अस्मिन् शास्त्रे सन्ति, अर्थात् वैशिष्ट्यं मीमांसायाः किं किम् अस्ति इति ज्ञातुं शक्नुमः। मीमांसायाः आवश्यकता का, किमर्थं मीमांसा अपेक्षिता अस्ति इत्यपि वयं ज्ञातुं शक्नुमः। प्राधान्येन इमे विषयाः भवन्ति। मीमांसा पदस्य अर्थः, मीमांसा नाम किम्, एवं समग्र मीमांसा दर्शने प्रतिपाद्यमानः विषयः कः, किमर्थं मीमांसायाः प्रवृत्तिः, मीमांसायाः अध्ययन प्रयोजनं किं, किमर्थम् अध्येतव्यम् इत्यादि विचाराः भवन्ति। मीमांसायाः नामान्तराणि, मीमांसायाः आवश्यकता, मीमांसायाः प्राचीनता एवं मीमांसायाः परंपरा का इत्यपि वयं ज्ञातुं शक्नुमः। पूजित विचारः इति मीमांसा दर्शनस्य नाम। मीमांसा नाम पूजित विचारः। अयम् अर्थः कस्मादागतः, मीमांसायाः पूजितत्वं कथं, विचारस्य पूजितत्वं कथं, किं क्रियते मीमांसायां, किमर्थम् एतादृशं नाम इत्युक्ते वेदवाक्यानां विचारार्थं प्रवृत्तम् इदं दर्शनं। वेदानां पूजितत्वम् अस्माभिः ज्ञातमेव। तर्हि तादृशवेदानां वेदवाक्यानाम् अर्थविचारः मीमांसया क्रियते इत्यतः अस्य दर्शनस्य नाम मीमांसा इति, पूजितविचारः इति। मान् धातोः सन् प्रत्यये कृते मीमांसा इति पदस्य निष्पत्तिः भवति। मान् धातुः एवं सन् प्रत्ययः। मान् धातोः जिज्ञासार्थे सन् प्रत्ययः वेदः। वस्तुतः सन् इति प्रत्ययस्य अर्थः भवति इच्छा। यतः इच्छार्थे विहितः प्रत्ययः भवति सन् इति, सन्नाम इच्छा। परन्तु मीमांसा इत्यत्र जिज्ञासार्थे सन् प्रत्ययस्य विधानं वर्तते। तर्हि मान् धातोः पूजार्थकत्वात् मान् नाम पूजा इत्यर्थः, सन् इति प्रत्ययस्य जिज्ञासा इत्यर्थः। एवं मेलयित्वा पूजित जिज्ञासा इत्यर्थः भवति। मान् सन् इत्युक्ते पूजित जिज्ञासा इति शक्यार्थः। जिज्ञासा इति अर्थस्य परित्यागं कृत्वा विचारः अर्थः लक्ष्यते क्वचित्। केचन जिज्ञासा इत्येव अर्थमेव अभ्युपगच्छन्ति, पूजित जिज्ञासा एव मीमांसा इति स्वीकुर्वन्ति। प्रौढग्रन्थेषु एतादृश निरूपणं भवति। विचारार्थस्य स्वीकारं कृत्वा अस्मिन् ग्रन्थे निरूपणं कृतमस्ति। एवं लक्ष्यार्थः विचारः स्वीकृतः, पूजित विचारः इत्यर्थः लक्षणीया भवति। वेदवाक्यानाम् अर्थविचारः क्रियते इत्यतः मीमांसायाः पूजितत्वम्। एवं मीमांसा नाम पूजित दर्शनं, पूजित विचारः, पूजित जिज्ञासा इति। लक्ष्यार्थम् आधारीकृत्य बहुत्र विचारः प्रचलति। पूजित विचारः इत्येव
मीमांसापदस्य अर्थः इति स्वीकुर्मः। मीमांसायाः कानि कानि नामानि सन्ति इति विचारः अग्रे प्रचलति। किमर्थं नाम्नः विचारः इत्युक्ते तेन मीमांसायाः वैशिष्ट्यं किम् इति ज्ञातुं शक्यते। इतरदर्शनस्य अपेक्षया इतरशास्त्राणाम् अपेक्षया मीमांसायाः किं वैशिष्ट्यम् इति वयम् अभ्युपगन्तुं शक्नुमः, अवगन्तुं शक्नुमः। अतः अयं विचारः पदवाक्यप्रमाणशास्त्राणि इति लोके प्रसिद्धानि सन्ति। पदवाक्यप्रमाणपारावारपारीणः इत्यपि प्रसिद्धिः क्वचित् भवति। पदवाक्यं नाम पदशास्त्रं नाम पदम् आश्रित्य प्रवृत्तं शास्त्रं, तत्तु व्याकरणं भवति। प्रमाणशास्त्रं नाम प्रमाणम् आश्रित्य प्रवृत्तं शास्त्रं, तत्तु न्यायदर्शनं भवति, न्यायशास्त्रं भवति। वाक्यशास्त्रं नाम वाक्यम् आश्रित्य प्रवृत्तं दर्शनं। वाक्यं वेदवाक्यं, वेदवाक्यमेव आश्रित्य इदं दर्शनं प्रवर्तते इत्यतः वाक्यशास्त्रम् इत्युक्ते मीमांसा एव भवति। एवं वेदवाक्यानाम् अर्थनिर्णयार्थं प्रवृत्तं दर्शनं वाक्यदर्शनं, वाक्यशास्त्रम्। एवं मीमांसा नाम वाक्यशास्त्रम् इति प्रसिद्धिः। अन्यत् नाम भवति विचारशास्त्रम्। पूर्वं निरूपितं शासनात् त्राणनाच्चैव शास्त्रमित्यभिधीयते। शास्तीति शास्त्रं, यत् अनुशास्ति शास्ति शासनं करोति तत् शास्त्रं। धर्मस्य आचरणं कथम् इति अनुशास्ति मीमांसा, अतः शास्त्रमिति नाम। वाक्यानाम् अर्थनिर्णयः क्रियते इत्यतः वाक्यशास्त्रमिति नाम। एवं वाक्यार्थविचारः प्रचलति मीमांसायां। वेदस्य एकैकवाक्यमपि स्वीकृत्य अर्थनिर्णयः क्रियते, अर्थविचारः क्रियते। अस्य वाक्यस्य कः अर्थः इति विचारः क्रियते इत्यतः विचारशास्त्रम् इति मीमांसायाः नाम। एवं अध्वरमीमांसा, मीमांसा नाम विचारः इत्यर्थः अवगतः। अध्वरः नाम यागः। एवं यागविचारः इत्युक्ते अध्वरमीमांसा। मीमांसायां यागादिरेव धर्मः इति यागादीनां धर्मस्वरूपाणां विचारः क्रियते। धर्मः एव विचार्यमाणः विषयः। धर्माख्यं विषयं वक्तुं मीमांसायाः प्रयोजनम् इति धर्मज्ञानमेव प्रयोजनं। धर्मः विचारणीयः विषयः। तादृशधर्मः कः इत्युक्ते यागादिः। यागः नाम अध्वरः, अतः मीमांसायाः नाम अध्वरमीमांसा इति। एवं धर्ममीमांसा, धर्मस्य विचारः प्राधान्येन क्रियते। अथातो धर्मजिज्ञासा इत्यस्मिन् सूत्रे धर्मस्य जिज्ञासार्थमेव मीमांसायाः अध्ययनं कर्तव्यं। धर्मज्ञानार्थमेव मीमांसायाः अध्ययनं कर्तव्यं। धर्मविचारार्थमेव मीमांसायाः अध्ययनं कर्तव्यम् इति निरूपितमस्ति। अतः धर्ममीमांसा इति अस्य शास्त्रस्य, अस्य दर्शनस्य अपरं नाम। एवं तर्कः इति, यथा न्यायशास्त्रे उच्यते तर्क्यन्ते प्रतिपाद्यन्ते पदार्थाः इति तर्कः इति तार्किकाः वदन्ति न्यायशास्त्रमाश्रित्य। मीमांसकाः तर्क्यन्ते प्रतिपाद्यन्ते वेदार्थाः इति तर्कः इति तर्कपदस्य प्रयोगं मीमांसायां कुर्वन्ति। यतोहि वेदार्थस्य प्रतिपादनं क्रियते इत्यतः तर्कः इति नाम। एवं न्यायः इति अपरं नाम। प्रत्येकमपि अधिकरणं न्यायः। मीमांसायाम् अधिकरणरूपेण विषयाः चर्चिताः भवन्ति। अधिकरणं नाम न्यायः। अधिकरणेन किं सिद्ध्यति इत्युक्ते न्यायः सिद्ध्यति। तादृश अधिकरणस्य विचारणात् न्यायः इत्यपि नाम। प्रमाणैः अर्थपरीक्षणं न्यायः इत्यपि अस्ति। एवम् एकैकेन अधिकरणेन सिद्धम् एकैकमपि न्यायं स्वीकृत्य अन्यत्र परीक्षणं क्रियते। अतः न्यायः इत्यपि युज्यते मीमांसायाः नाम। एवं कर्ममीमांसा इति अपरं नाम। कुतः इत्युक्ते कर्मणः मीमांसा कर्ममीमांसा। मीमांसा नाम विचारः,
कर्मणः विचारः मीमांसायां भवति। कर्म नाम धर्मः, एवं धर्मस्य विचारः क्रियते इत्यतः कर्ममीमांसा इति नाम। एवं जैमिनिनयः, नयः नाम शास्त्रं, जैमिनिनयः नाम जैमिनिना प्रणीतं शास्त्रं। यतः मीमांसायाः सूत्रकारः भवति जैमिनिः, तादृश जैमिनिना प्रणीतं दर्शनं, प्रणीतं शास्त्रम्, अतः जैमिनिनयः इति नाम। तन्त्रम् इत्यपि अपरं नाम। तन्यते विस्तीर्यते पदार्थाः वेदार्थाः इत्यतः तन्त्रम्। वेदार्थस्य विस्तारणं क्रियते, विवरणं क्रियते, अतः तन्त्रम् इत्यपि नाम। मीमांसा तन्त्रं, मीमांसा शास्त्रम् इति नाम भवति। एवं पूर्वमीमांसा, वेदस्य भागद्वयं भवति, पूर्वभागः उत्तरभागः इति, कर्मकाण्डं ज्ञानकाण्डम् इति। वेदस्य पूर्वभागस्य विचारणात् पूर्वमीमांसा इति नाम। एवं द्वादशाध्यायी इत्यपि नाम भवति। द्वादशाध्यायी इत्युक्ते अध्यायरूपेण मीमांसायां विचाराः भवन्ति। पूर्वं मीमांसा, मीमांसायाम् अध्यायाः, अध्याये पादाः, पादे अधिकरणानि इति एवं विचाराः प्रचलन्ति। कति अध्यायाः मीमांसायां सन्ति इति अस्माभिः अवलोकितं। मीमांसायां 12 अध्यायाः सन्ति, अतः द्वादशाध्यायी इति नाम। एवं 12 लक्षणी इत्यपि नाम। लक्षणं नाम अध्यायः इत्यर्थः। मीमांसायां 12 अध्यायाः सन्ति इति द्वादशाध्यायी इति नाम आगतम्। एवं लक्षणम् इति पदस्यापि अध्यायः अर्थः, अतः 12 लक्षणी इति नाम समायातम्। एवं प्राधान्येन 12 नामानि सन्ति। मीमांसायाः वैशिष्ट्याधारेण, विचार्यमाण विषयाधारेण, स्वरूपस्य आधारेण, कर्तुः आधारेण, विचार्यमाण प्राधान्य विषयानुसारेण एतादृशनामानि सन्ति। वाक्यशास्त्रं, विचारशास्त्रम्, अध्वरमीमांसा, धर्ममीमांसा, तर्कः, न्यायः, कर्ममीमांसा, जैमिनिनयः, तन्त्रं, पूर्वमीमांसा, द्वादशाध्यायी, 12 लक्षणी इति 12 नामानि प्राधान्येन भवन्ति। मीमांसायाः सूत्रकारः कः इत्युक्ते पूर्वं चिन्तितं जैमिनिः इति। सूत्ररूपेण मीमांसां निबद्धवान् जैमिनिः इति। पूर्वम् एका रूपरेखा नासीत्। मीमांसायाः निबन्धनं सूत्ररूपेण कृतं जैमिनिना, अतः सूत्रकारः मीमांसायाः इति प्रसिद्धिः आगता अस्ति। जैमिनिः सूत्रकारः। एवं भाष्यकारः सूत्राणाम् उपरि भाष्यं प्रणीतमस्ति। तादृशभाष्यस्य रचनाकारः कः इत्युक्ते शबरस्वामी। एवं शबरः भाष्यकारः, वार्तिककारः कुमारिलभट्टः, कुमारिलभट्टः इत्यादिना प्रसिद्धिः वर्तते। भाष्यस्य उपरि वार्तिकम् अनेन प्रणीतम्। इतरदर्शनवत् इतरशास्त्रवत् पूर्वं वार्तिकं भाष्यम् अनन्तरम् इति तु मीमांसायां तु नास्ति। मीमांसायाम् आदौ सूत्रं, तदनन्तरमेव भाष्यं। व्याकरणादिषु पूर्वं वार्तिकमायाति, अनन्तरं भाष्यमायाति, परन्तु मीमांसायां तु पूर्वं सूत्रं, तदुपरि भाष्यं, तदुपरि वार्तिकम् इति क्रमः दृश्यते। एवं वृत्तिरपि क्वचित् लभ्यते। वृत्तिकारस्य निर्देशः क्वचित् ग्रन्थे दृश्यते। वृत्तिकारस्य यद्यपि ग्रन्थः न लभ्यते, परन्तु वृत्तिकारः एतन्नाम्ना वर्तते इति अस्माभिः तत्र तत्र ग्रन्थेषु ज्ञातुं शक्यते। कः वृत्तिकारः मीमांसायाः इत्युक्ते उपवर्षः भवति। तर्हि एतेषां नामस्मरणं कथम् इत्युक्ते कण्ठस्थीकरणं कदाचित् कष्टाय स्यात्, कदाचित् विस्मरणाय भवति। अतः अयं मङ्गलश्लोकः
तेषां नामानि ज्ञापयति। निगमाय सुकर्म बोधिने मुनये जैमिनये च सूत्रिणे शबराय च भाष्यकारिणे नम ईशाय कुमारिलात्मने इति। निगमः वेदः, वेदः प्राधान्येन सुकर्म एव बोधयति। समीचीनं कर्म यदस्ति तमेव बोधयति। अतः तादृश वेदाय नमः इति अस्मिन् मंगलश्लोके निरूप्यते। सुकर्मबोधी यः निगमः वेदः तं प्रति नमनम् इति। यद्यपि कुकर्मणः अपि विचारः क्रियते, सुकर्मणः अपि विचारः क्रियते। सुकर्मणः विचारः कुतः क्रियते इत्युक्ते अनुष्ठानाय, कुकर्मणः अनुष्ठानाय अर्थात् अननुष्ठानाय, अर्थात् अधर्मस्य विचारः कुतः क्रियते इत्युक्ते अननुष्ठानाय। कुकर्म भवति अधर्मः। मुनये जैमिनये च सूत्रिणे, जैमिनये सूत्रिणे नमः इति। अनेन ज्ञायते सूत्रकारः जैमिनिः इति। इं सुलभेन स्मर्तुं शक्यते। शबराय च भाष्यकारिणे, भाष्यकारी कः इत्युक्ते शबरः। नम ईशाय कुमारिलात्मने, अतिरिक्तः कः इत्युक्ते कुमारिलः, सः वार्तिककारः। यतोहि सूत्रकारस्य निर्देशः जातः, भाष्यकारस्य निर्देशः जातः अस्ति, तदनन्तरम् अवशिष्टं वार्तिकं, तस्य वार्तिकस्य प्रणेता भवति कुमारिलः। प्रकृतग्रन्थः भवति मीमांसाशास्त्रप्रवेशिनी इति। मीमांसाशास्त्रे सुलभप्रवेशाय मुरलीधरशर्ममहाभागानां मार्गदर्शने देवनाथन् आचार्याणां सम्पादकत्वे मया विरचितः ग्रन्थः भवति। राष्ट्रीयसंस्कृतविद्यापीठे तिरुपतिस्थे अस्य ग्रन्थस्य प्राप्तिर्भवति। मंगलश्लोकः निगमाय सुकर्मबोधिने मुनये जैमिनये च सूत्रिणे शबराय च भाष्यकारिणे नम ईशाय कुमारिलात्मने। भातु जैमिनि रमेशपादजा वल्गिता शबर शंभुमूर्धनि श्रीकुमारिल भगीरथानुगा वाक्यशास्त्रसुरवाहिनी सदा। इदानीं ग्रन्थस्य पंक्तिं पश्यामः। द्वितीयपाठस्य अस्य अध्ययनेन किं लभ्यते, किं प्रयोजनम् इत्युक्ते वयम् एनं पाठं पठित्वा मीमांसा इति पदस्य परिचयं प्राप्नुमः। मीमांसा नाम किं, मीमांसा पदार्थः कः इति ज्ञानम् अस्य ग्रन्थस्य अध्ययनेन भवति। अर्थञ्च अवगच्छामः। मीमांसा पदार्थः कः इति जानीमः। मीमांसा इति पदस्य निष्पत्तिं जानीमः। मीमांसा पदस्य व्युत्पत्तिः का इति ज्ञातुं शक्यते। मीमांसाशास्त्रस्य विविधनाम्नां परिचयं प्राप्नुमः। कानि नामानि सन्ति, मीमांसायाः वैशिष्ट्यं किं, मीमांसा प्रतिपाद्यमानविषयः कः इत्यादि ज्ञानम् अनेन अध्ययनेन भवति। मीमांसायाः नानानाम्नां सत्त्वे कारणम् अवगच्छामः। किमर्थम् एतादृशं नाम इत्यपि ज्ञातुं शक्यते। एवं मीमांसायाः पदव्युत्पत्तिं प्रदर्शयति एतत् चित्रं। मान् धातुः सन् प्रत्ययः, मान् पूजायामिति धातुपाठः, पूजार्थे अयं धातुः वर्तते, अतः पूजितविचारः इत्यर्थः। सन् प्रत्ययस्य लक्षणया विचारः अर्थः, पूजितविचारः इति मीमांसापदस्य अर्थः भवति। मीमांसायाः नामानि कानि इत्युक्ते तन्त्रं, तर्कः, वाक्यशास्त्रं, विचारशास्त्रं, धर्मशास्त्रं, कर्ममीमांसा, धर्ममीमांसा, अध्वरमीमांसा, द्वादशलक्षणी, द्वादशाध्यायी, पूर्वमीमांसा इत्यादिना बहूनि नामानि सन्ति। एवं अस्य पाठस्य अध्ययनप्रयोजनं किं, मीमांसापदनिष्पत्तिः का, मीमांसायाः नामानि कानि इति निदर्शनं कृतमस्ति, प्रदर्शनं कृतमस्ति। ग्रन्थस्य पंक्तिः इत्थं भवति। मीमांसा नाम पूजितविचारः। मीमांसापदस्य अर्थः अनेन प्रकटितः। मीमांसा इत्युक्ते कः अर्थः इत्युक्ते पूजितविचारः। धर्मे प्रमाणं वेदः। मीमांसा शास्त्रमर्यादया मूलभूतप्रमाणं किम् इत्युक्ते वेदः।
तादृश वेदवाक्यानां धर्माधर्मयोश्च विचारः क्रियते इत्यतः मीमांसायाः पूजितत्वं भवति। धर्मः पूजितः भवति एवं वेदार्थः अपि पूजितः। एवं पूजारूपस्य वेदवाक्यस्य धर्मस्य च विचारः क्रियते इत्यतः मीमांसायाः अपि पूजितत्वं। वेदस्य यस्मात् पूजितत्वं तस्मात् मीमांसायाः अपि पूजितत्वं भवति। मान् पूजायाम् इति पूजार्थकः मान् इति धातुः अस्ति। मान् पूजायाम् इति धातुपाठः। मान् धातोः अर्थः कः इत्युक्ते पूजा। एवं मान् पूजायाम् इति पूजार्थकः मान् इति धातुः अस्ति। तस्मात् धातोः जिज्ञासार्थे सन् इति प्रत्यये कृते मीमांसा इति शब्दस्य निष्पत्तिः। पूजार्थकः मान् धातुः एवं सन् प्रत्ययः पूजित जिज्ञासा इति मीमांसायाः अर्थः भवति। जिज्ञासा तो पुरुषेण कर्तुं न शक्यते। जिज्ञासा ज्ञानविषयिणी भवति। इच्छा तो स्वयं कर्तुं न शक्यते, पुरुषेण कर्तुं न शक्यते। स्वयं उदेति। अस्माभिः पुरुषेण कर्तुं न शक्यते। अतः पुरुषेण कर्तुं न शक्यते यस्मात् कारणात् तस्मात् जिज्ञासा पदस्य विचारार्थे लक्षणा स्वीक्रियते। तथा च मीमांसा इति शब्दस्य अर्थः पूजित विचारः इति भवति। एवं मान् धातोः सन् प्रत्यये कृते मीमांसायाः निष्पत्तिः पूजित विचारः इति मीमांसा पदस्य अर्थः इति प्रधानः विषयः। चित्रमपि एतादृशम् अर्थमेव प्रदर्शयति। मान् धातुः सन् प्रत्ययः मीमांसा इति पदस्य निष्पत्तिः। पूजित जिज्ञासा इति अर्थः भवति। जिज्ञासा नाम विचारार्थे लक्षणा स्वीकृता। एवञ्च पूजित जिज्ञासा पूजित विचारः इत्यर्थः भवति। मीमांसायाः अर्थः पूजित विचारः। मीमांसा शब्दः जिज्ञासा शब्दश्च लक्षणीया विचारार्थकौ एव। जिज्ञासा पदस्य अर्थः भवतु, मीमांसा पदस्य लक्षणीया कः अर्थः इत्युक्ते विचारः एव। अतः धर्ममीमांसा धर्मजिज्ञासा, कर्ममीमांसा कर्मजिज्ञासा, ब्रह्ममीमांसा ब्रह्मजिज्ञासा इत्यादिना व्यवहारोऽपि संगतः भवति। यतोहि मीमांसा पदस्य यः अर्थः स एव जिज्ञासा पदस्यापि अर्थः। अर्थात् द्वयोः पदयोः अर्थः विचारः इति। अतः धर्ममीमांसा धर्मजिज्ञासा इत्यादिना प्रयोगः दृश्यते। अर्थस्तु समानः एव। मीमांसायाः नामान्तराणि कानि नामानि सन्ति मीमांसायाम् इति अस्माभिः चिन्तितं। मीमांसायाः प्राचीनतमं नाम न्यायशास्त्रम् इति। मीमांसा शास्त्र का बहुत पुराना नाम है न्यायशास्त्र, क्योंकि न्याय हर एक अधिकरण को मीमांसा में न्याय कहते हैं। इसलिए न्याय माने मीमांसा यहाँ गृहीत होगा। ऐसा ही तंत्रम, तर्कः, वाक्यशास्त्रम, धर्मशास्त्रम, कर्ममीमांसा, धर्ममीमांसा, विचारशास्त्रम, द्वादशलक्षणी, अध्वरमीमांसा, द्वादशाध्यायी, पूर्वमीमांसा, इस रूप में बहुत प्रकार से नाम है। मीमांसायां विशेषतया वेदवाक्यानाम एव विचारः क्रियते। वेदवाक्यों का विचार मीमांसा में चलता है, इसलिए वाक्यशास्त्र मीमांसा कहते हैं। वेदवाक्यार्थस्य निर्णयार्थं प्रवृत्तं शास्त्रं मीमांसा शास्त्रम्। वेदवाक्यानां यः अर्थः भवति तादृश अर्थस्य निर्णयार्थं प्रवृत्तं दर्शनम्। अतएव मीमांसायाः वाक्यशास्त्रम विचारशास्त्रम इति नाम। मीमांसा दर्शन जो है वेदवाक्यों का विचार करता है। वाक्यशास्त्र वेदवाक्यों का विचार करता है, इसलिए वाक्यशास्त्र भी नाम आ गया और विचारशास्त्र ऐसा भी नाम आया। इति नाम संगच्छते। मीमांसायां विचारपुरस्सरं वेदार्थाः निश्चीयन्ते। वेदार्थों का निश्चय करने के लिए मीमांसा दर्शन प्रवृत्त है, इसलिए मीमांसा दर्शन का दूसरा नाम वाक्यशास्त्र और विचारशास्त्र ऐसा है। अतः मीमांसायाः तर्कः इति नाम। तर्क्यन्ते प्रतिपाद्यन्ते वेदार्थाः इति
एतादृशदर्शनस्य नाम भवति। धर्मस्य विचारः मीमांसायां प्रवर्तते। मीमांसा दर्शन क्यों है? माने धर्म का विचार के लिए, धर्म का स्वरूप क्या है, धर्म का अनुष्ठान कैसे चलना है, इस तरह का विचार करने के लिए मीमांसा शास्त्र की प्रवृत्ति है। इसलिए मीमांसा दर्शन का एक नाम है धर्म मीमांसा। अध्वर शब्दस्य अर्थः यागः। मीमांसायां प्राधान्येन यागादिकर्मणां विचारः भवति। यागादि धर्म का विचार मीमांसा में चलता है, इसलिए मीमांसा दर्शन को अध्वर मीमांसा भी कहते हैं। अध्वर पद का अर्थ है याग। याग विचार मीमांसा में चलता है, इसलिए इस दर्शन का एक नाम है अध्वर मीमांसा। मीमांसायां 12 अध्याया सन्ति। मीमांसा दर्शन में 12 अध्याय है, इसलिए इस दर्शन का एक नाम है द्वादशाध्यायी, 12 लक्षणी। लक्षण पद का अर्थ है अध्याय, इसलिए मीमांसा में जिसलिए 12 अध्याय है, इसलिए इस दर्शन का नाम पड़ा द्वादशाध्यायी, 12 लक्षणी ऐसा। इति नामयुक्तं भवति। वेदस्य पूर्वभागस्य नाम कर्मकाण्डं, तादृश पूर्वभागं मीमांसा विचारयति, अतः पूर्वमीमांसा इति संगतं भवति। वेद का प्रधान रूप से 2 भाग है, पूर्व भाग और उत्तर भाग। उत्तर भाग का विचार करने के लिए पूर्व मीमांसा की प्रवृत्ति है, इसलिए इस पूर्व मीमांसा को, इस मीमांसा दर्शन को पूर्व मीमांसा कहते हैं। पूर्व मीमांसा इति नाम संगतं भवति। वेदार्थान् विचारयति अस्मान् रक्षति इति तंत्रम। वेदार्थ का विचार करता है मीमांसा, इसलिए इस दर्शन का नाम पड़ा तंत्रम वेदार्थानां विस्तारणात्। किमर्थम् एतादृशं नाम आगतम् इति वक्तुम् एतादृश चित्रमस्ति। वेदार्थ का विस्तार करता है मीमांसा दर्शन, इसलिए मीमांसा दर्शन का नाम है तंत्रम। वेदार्थ विचारस्य प्रतिपादनात् तर्कः। तर्क्यन्ते प्रतिपाद्यन्ते वेदार्थाः। वेदार्थ का प्रतिपादन करता है। वेद का अर्थ क्या है? सोमेन यजेता। इस तरह का एक एक वाक्य लेके सोम पद का अर्थ क्या है, तृतीया विभक्ति का अर्थ क्या है, यजेता पद का अर्थ क्या है, पूरा वाक्य का सोमेन यजेता वाक्य, इस तरह का वाक्य का अर्थ क्या है, ऐसा विचार चलता है। वेदार्थ विचारस्य प्रतिपादनात्, वेदार्थ का प्रतिपादन करता है, इसलिए मीमांसा दर्शन का नाम पड़ा तर्क ऐसा। वाक्य शास्त्रम विचार शास्त्रम ऐसा भी नाम है। वेदवाक्यानां विचारणात्, वेदवाक्यों का विचार करता है, इसलिए इस दर्शन का नाम पड़ा वाक्य शास्त्रम और विचार शास्त्रम। धर्म रूप यागादि कर्मणः विचारात्, धर्म रूप में जो याग है उस तरह का याग का विचार करता है मीमांसा, इसलिए इस मीमांसा दर्शन का नाम पड़ा धर्मशास्त्रम। कर्म मीमांसा, धर्म मीमांसा, अध्वर मीमांसा ऐसा, क्योंकि अध्वर पद का अर्थ भी याग है, धर्म भी याग है। कर्म माने कर्म पद से धर्म को ही लेंगे और धर्म माने याग है, इसलिए धर्म मीमांसा, कर्म मीमांसा, अध्वर मीमांसा इस तरह का नाम आया। द्वादशाध्यायी 12 लक्षणी, 12 अध्याय है मीमांसा में, इसलिए द्वादशाध्यायी 12 लक्षणी इसे पुकारते हैं। पूर्व मीमांसा प्रसिद्ध पद है। वेदस्य पूर्व भागस्य विचारणात्, वेद का पूर्व भाग का विचार करता है मीमांसा, इसलिए इस दर्शन का नाम है पूर्व मीमांसा। मीमांसा इति शब्दः मान इति धातोः निष्पन्नः। धातुपाठ जब पाणिनि का धातुपाठ जब देखेंगे उसमें मान धातु मिलता है, उस मान धातु से निष्पन्न पद है मीमांसा। मान धातु पूजार्थे प्रयुक्तः। मान धातु का अर्थ क्या है? वो पूजार्थ में है। मान पूजायाम ऐसा धातुपाठ है, इसलिए मान धातु का अर्थ है पूजा। पूजित विचारः इति मीमांसा शब्दस्य अर्थः। प्रकृति प्रत्यय दोनों मिला करके पूजित विचार ऐसा अर्थ निकलता है। तो मीमांसा पदस्य अर्थः कः इत्युक्ते पूजित विचारः। एतदेव अस्माभिः स्वीकर्तव्यम्, अन्यथा क्वचित् विवरणं दृश्यते, परन्तु पूजित विचारः इत्येव अर्थः अस्माभिः स्वीकर्तव्यः। मीमांसया वेदवाक्यानां विचारः क्रियते। मीमांसायाः कार्यं किम् इत्युक्ते
वेदवाक्यानाम् अर्थनिर्णयः, एतदेव प्राधान्यम। मीमांसा किस लिए है? माने वेदवाक्यों का अर्थ निर्णय के लिए है, अर्थ विचार के लिए मीमांसा है। अतः प्राधान्येन मीमांसायाः नाम वाक्यशास्त्रम। मीमांसा में इस पाठ्यक्रम में जो जो प्रश्न आएगा उस प्रश्न का निरूपण है। मीमांसा इति पदस्य अर्थः कः? मीमांसा इति पदस्य अर्थः भवति पूजितविचारः इति। धर्मं प्रति परमं प्रमाणं किं, मुख्यं प्रमाणं किम् इत्युक्ते अस्य प्रश्नस्य समाधानं भवति वेदः। एवम् एतादृशरूपेण एकाङ्कप्रश्नाः भवन्ति। अनन्तरम् एकेन वाक्येन समाधत्ता इत्यपि एकवाक्यसमाधानकं समाधानकः प्रश्नः। अनन्तरं परस्परयोजनम्, एवं बहुविकल्पप्रश्नाः, एवं रिक्तस्थानपूरणम् इति पञ्चाङ्कानां प्रश्नाः, दशाङ्कानां प्रश्नाः इति केचन प्रश्नाः अत्र भवन्ति। मीमांसायाः प्रवृत्तिः अस्माभिः दृष्टा। वेदार्थस्य विचारार्थमेव मीमांसायाः प्रवृत्तिः। वेदार्थनिर्णयः, वेदार्थस्य निर्णयार्थमेव मीमांसायाः प्रवृत्तिः। मीमांसा कस्मादागता इति विचारः अग्रे प्रचलति। ब्रह्मणा इयं मीमांसा समागता अस्ति। वाक्यमपि दक्षिणपुटे पश्यामः। ब्रह्मा प्रजापतये मीमांसां प्रोवाच, सोऽपि इन्द्राय, सोऽपि आदित्याय, स च वसिष्ठाय, सोऽपि पराशराय, पराशरः कृष्णद्वैपायनाय, सोऽपि जैमिनये इति ब्रह्मणा समारब्धं शास्त्रमिदं। ब्रह्मा प्रजापतिं प्रति उपदिष्टवान् मीमांसाम्। एवं प्रजापतिः इंद्रम् उपदिष्टवान्, इंद्रः आदित्यम् उपदिष्टवान्, आदित्यः वसिष्ठम् उपदिष्टवान्, वसिष्ठः पराशरम् उपदिष्टवान्, पराशरः कृष्णद्वैपायनम् उपदिष्टवान्, सः जैमिनिं प्रति उपदिष्टवान्। एतादृशरूपेण मीमांसा समागता अस्ति। तस्य निरूपणं क्रियते। वैदिकेषु कर्मसु पुरुषाणां प्रवृत्तिसिद्ध्यर्थं वेदवाक्यानां व्याख्यानस्य आवश्यकता अभूत्। वेदवाक्यं बहु विस्तृतमस्ति, बहूनि वाक्यानि वेदे सन्ति। तादृशवाक्यानाम् अर्थविचारार्थं मीमांसायाः अपेक्षा अस्ति। कस्य वाक्यस्य कः अर्थः इति अवगन्तुं मीमांसायाः अपेक्षा भवति। प्रवर्तकं निवर्तकं वा वेदवाक्यम् अतीव विस्तृतम्। मीमांसायाः विस्तृतिः बहुधा अस्ति इत्यतः तस्य विचारार्थं मीमांसायाः अपेक्षा अस्ति। अतएव व्याख्यानरचनायाः अपेक्षा समागता। मीमांसा वेदवाक्यानाम् अर्थनिरूपणार्थं मीमांसायाः अपेक्षा भवति। कदाचित् भ्रान्तिरपि भवितुमर्हति। यदि विचारं न कुर्मः कदाचित् संशयः स्यात्। तादृशसंशयस्य निवारणार्थमेव मीमांसायाः अपेक्षा भवति। तस्य वेदस्य पूर्वभागस्य कर्मकाण्डस्य अर्थविचारार्थं पूर्वमीमांसा प्रवृत्ता। एवं पूर्वभागस्य अर्थविचारार्थमेव मीमांसायाः अपेक्षा इति अस्मिन् पाठ्यक्रमे ज्ञायते। एवं मीमांसायाः परम्परापि अस्माभिः दृष्टा अस्ति। मीमांसायाः सूत्रकारः भवति जैमिनिः, भाष्यकारः शबरः, वार्तिककारः कुमारिलः, वृत्तिकारः उपवर्षः इति ग्रन्थस्य कर्तुः एवं भाष्यकर्तुः, सूत्रकर्तुः, वार्तिककर्तुः नामानि भवन्ति। एवं समग्रस्य अस्य पाठस्य अध्ययनेन किं लभ्यते, किं प्राप्तुं शक्यते इत्युक्ते मीमांसायाः आवश्यकता, एवं मीमांसायाः कर्तुः अनन्तरं परम्परायाः ज्ञानं भवति। तदनु एकाङ्कप्रश्नाः, अनन्तरम् एकवाक्यात्मकप्रश्नाः, परस्परयोजनं, बहुविकल्पप्रश्नाः इति एवं रूपेण प्रश्नाः भवन्ति। एकं प्रश्नं वयम् इदानीं पश्यामः। मीमांसायाः परम्पराम् अयं नान्तर्भवति। या ब्रह्मा प्रजापते मीमांसां प्रोवाच इत्यादि रूपेण या परम्परा अस्माभिः दृष्टा, तादृशपरम्परायाम् अयं नान्तर्भवति इति अस्य प्रश्नस्य आशयः। उत्तरं किम् इत्युक्ते अक्षपादः। जैमिनिः मीमांसा परम्परायां भवति, ब्रह्मापि भवति, इन्द्रोपि भवति इत्यतः अक्षपादः न भवति, अतः एतद् उत्तरं नास्ति। एवम् अग्रिमः प्रश्नः, मीमांसायाः इदं न नाम। अध्वरमीमांसा उत्तरमीमांसा वाक्यशास्त्रमिति मीमांसायाः एव नाम भवति, अतः पदशास्त्रमिति व्याकरणस्य नाम। एवम् एतत् समाधानं नास्ति इति उत्तरम्।
सर्वेभ्यः धन्यवादाः।